वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ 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 वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां
शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां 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 वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां
वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ वन्दे वाञ्छितलाभाय
चन्द्रार्थकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां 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 वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे
वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्
ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ॐ वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्